सर्वेभ्य नमो नमः। मम नाम शिंदे अमोदः अस्ति। लातूर मध्ये शारदा संस्कृत क्लासेस इति नाम्ना विशेष वर्गं चालयामि। अधुना एका आनंददायी वार्ता एषा वर्तते। एषः राजेन्द्र महाजन महोदयः वर्तते। श्री देशिकेन्द्र विद्यालयस्य सेवानिवृत्तः अध्यापकः अस्ति आङ्ग्लभाषायाः। एतेन महोदयेन बहु सुन्दराणि गीतानि गीतवन्तः। अनन्तरं तेषां गीतानां श्रवणं मया कृतं। तदनन्तरं मम मनसि अपि रुचिः निर्माणम् अभवत्। अहमपि एकमेकं गीतं गातुं शक्नोमि इति। अनन्तरं महोदयेन सह मम अस्माकं गृहे प्रायः 5-6 वर्षाणि अतीतानि मेलनम् अभवत्। तदनन्तरम् अहम् एकं गीतं महोदयं श्रापितवान्। तदनन्तरं महोदयेन बहु प्रसन्नः भूत्वा मम पृष्ठे शाबास्की दत्तं। तावत्तः अधुना पर्यन्तम् अहम् एतं महाजन महोदयं मम संगीत गीतानां गुरुः मन्ये। अतः सर्वेषाम् आद्यं कर्तव्यं वर्तते यस्मात् ज्ञानं लभते सः गुरुः इत्युक्ते संगीतस्य ज्ञानमस्तु, चतुश्चक्रिका यानस्य ज्ञानमस्तु, तदनन्तरं संस्कृत भाषायाः ज्ञानमपि अस्तु। तदनन्तरं कथं भाषणं करणीयं, सम्भाषणं कथं करणीयम्, अस्माकं वेशभूषा केशभूषा कथम् आवश्यकम्, एतस्य मार्गदर्शनं यस्मात् लभते सः अस्माकं गुरुः एव। एतत्तु 100% सत्यं वर्तते। अस्माकं माता पिता अस्माकं सर्वश्रेष्ठः अद्य गुरुवर्यः वर्तते। तदनन्तरं मम जीवने रामदासजी महोदयन सादृशः, डॉक्टर विरूपाक्ष शिवाचार्य महोदयन सादृशः, समीर भाई चतुश्चक्रिका यानस्य गुरुवर्य वर्तते, तेषां सादृशः, तदनन्तरं राजेन्द्रजी महाजन महोदयन सादृशः बहवः जनाः मम जीवने गुरुं भूत्वा आगतवन्तः। तेषां सर्वेषां मार्गदर्शनेन अहम् अधुना स्वयम् अस्मि। अतः मनसा सर्वेषां मनपूर्वकम् आभारं व्यक्तं करोमि, धन्यवादं व्यक्तं करोमि। एकं मम महागुरु अपि वर्तते, प्रायः मम जीवने आगता आसीत् सा। अस्तु, धन्यवादः तेषामपि।